संस्कृत भाषा शिक्षण में आपका हार्दिक स्वागत है। पूर्व पाठ में हमने इकारांत, उकारांत और ऋकारांत शब्दों के द्वितीय विभक्ति रूपों की जानकारी प्राप्त की है। इस पाठ में उनका अभ्यास करेंगे। द्वितीय विभक्ति के बारे में और भी जानकारी प्राप्त करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। वयं पूर्वतन पाठे इकारान्त, उकारान्त, ऋकारान्त शब्दानां द्वितीया विभक्तेः एकवचन बहुवचन रूपाणां परिचयं प्राप्तवन्तः। इदानीं पुनः तेषां किञ्चित् अभ्यासं कुर्मः। यथा राधा सन्धीन् पठति, गोपालः साधून् पृच्छति, भोजः कवीन् सम्मानयति, राधा मुनीन् नमति, सः साधून् पृच्छति, पिता भ्रातॄन् वदति। इदानीं भवन्तः द्वितीया विभक्तेः बहुवचन रूपाणि उपयुज्य एकैकं वाक्यं वदन्तु। भवान् वदतु। शिक्षकः धातून् पाठयति। उत्तमम्। बालिका बिन्दून् लिखति। गोपालः मणीन् गणयति। उत्तमम्। रावणः बाहून् उत्तोलयति। माता भ्रातॄन् पृच्छति। उत्तमम्। वैद्यः व्याधीन् दूरीकरोति। उत्तमम्। सः तरून् आरोहति। उत्तमम्। गृहस्थः अतिथीन् तोषयति। उच्चैः वदतु। गृहस्थः अतिथीन् तोषयति। उत्तमम्। माता शिशून् नयति। कृषिकः पशून्। उत्तमं। पुनः वदतु। कृषिकः पशून् पालयति। उत्तमं। भवती वदतु। बालकः अणून् परीक्षते। उत्तमं। पर्वतारोही गिरीन् आरोहति। महाराजः कवीन् सम्मानयति। उत्तमं। पिता भ्रातॄन् आह्वयति। भिक्षुकः दातॄन् पृच्छति। उच्चैः वदतु। भिक्षुकः दातॄन् पृच्छति। सा ऋषीन् नमस्करोति। राकेशः क्रीडालून् वदति। राधिका जन्तून् पश्यति। उत्तमं। राजेशः मुनीन् नमति। अभियन्ता सेतून् निर्माति। इकारान्त शब्दानां द्वितीया विभक्तौ एवं रूपाणि भवन्ति। यथा सन्धिः प्रथमा विभक्तौ, द्वितीया विभक्तौ सन्धिं, सन्धी, सन्धीन्। मुनिः प्रथमा विभक्तौ, मुनिं, मुनी, मुनीन् द्वितीया विभक्तौ। एवमेव उकारान्त शब्दानां द्वितीया विभक्तौ एवं रूपाणि भवन्ति। जन्तुः प्रथमा विभक्तौ, जन्तुं, जन्तू, जन्तून्। साधुः प्रथमा विभक्तौ, साधुं, साधू, साधून्। पशुः प्रथमा विभक्तौ, पशुं, पशू, पशून्। एवं द्वितीया विभक्तौ रूपाणि भवन्ति। ऋकारान्त शब्दानां एवं रूपाणि भवन्ति। यथा पिता प्रथमा विभक्तौ, द्वितीया विभक्तौ पितरं, पितरौ, पितॄन्। भ्राता प्रथमा विभक्तौ, भ्रातरं, भ्रातरौ, भ्रातॄन्। द्वितीया विभक्तेः प्रयोग विषये अन्यमपि एकम् अंशं जानीमः। वयं
प्रतिनित्यम् अनेकानि क्रियापदानि उपयुञ्ज्महे। क्रियापदस्य मूलं रूपं धातुः इति कथ्यते। धातवः द्विसहस्राधिकाः सन्ति इति वयं जानीमः। तत्र सकर्मकाः धातवः अकर्मकाः धातवः इति विभागः भवति। सकर्मकधातूनां प्रयोगं यदा कुर्मः तदा त्वा प्रत्ययान्तात् पूर्वं द्वितीया विभक्तिः भवति। यथा अहं पाठं पठित्वा शालां गच्छामि, अहं जलं पीत्वा निद्रां करोमि, गोविन्दः पाठं ज्ञात्वा लिखति। त्वा प्रत्ययान्तानां रूपाणां प्रयोगः कथम् इति भवन्तः जानन्ति एव। तथापि किञ्चित् पुनः स्मरामः। एकैकं वाक्यं वदन्तु। अहं क्षीरं पीत्वा निद्रां करोमि। उत्तमम्। माला श्लोकान् पठित्वा लिखति। उत्तमम्। अहं पाठं पठित्वा परीक्षां लिखामि। अहं गीतं श्रुत्वा नृत्यं करोमि। उत्तमम्। भवान् वदतु। सः पाठं लिखित्वा क्रीडति। उत्तमम्। सेवकः कार्यं कृत्वा गृहं गच्छति। अहं कोशं पठित्वा विषयं जानामि। रामः भोजनं कृत्वा पठति। उत्तमम्। सः पाठं पठित्वा क्रीडति। माला क्षीरं पीत्वा निद्राति। रामः कार्यं कृत्वा गच्छति। पठित्वा पीत्वा कृत्वा इत्यादीनि रूपाणि त्वा प्रत्ययान्तानि रूपाणि। एतस्मात् पूर्वं द्वितीया विभक्तिः अस्ति। यथा पाठः प्रथमा विभक्तौ, द्वितीया विभक्तौ पाठं, पाठं पठित्वा, क्षीरं पीत्वा। वदन्तु। एवं त्वातः पूर्वं द्वितीया विभक्तिः भवति। पिछले पाठ में आपने त्वा प्रत्यांतों का प्रयोग जान ही लिया। अब आप जान गए होंगे कि जब हम त्वा प्रत्यांत रूपों का प्रयोग करते हैं तब उसके पहले द्वितीय विभक्ति होती है। जैसे सः पाठं पठित्वा क्रीडति, माला क्षीरं पीत्वा निद्राति। लेकिन अकर्मक धातुओं का प्रयोग किया जाए तो उसमें द्वितीय विभक्ति नहीं होती, क्योंकि उसमें कर्म ही नहीं होता है। एवं एकवचन रूपाणि उपयुज्य वयं बहूनि वाक्यानि उक्तवन्तः एव। इदानीं बहुवचन रूपाणि उपयुज्य कानिचन वाक्यानि वदामः। यथा सः पाठान् पठित्वा विद्यालयं गच्छति,
कोशान् नीत्वा ग्रन्थालये स्थापयति। आपणान् गत्वा वस्तूनि आनयति। कार्यालयान् गत्वा वदति। इदानीं भवन्तः एकैकं वाक्यं वदन्तु। भवती वदतु। सः लेखकान् दृष्ट्वा सन्तुष्टः। उत्तमम्। अर्चकः मन्त्रान् उक्त्वा पूजां करोति। उत्तमम्। कविः लेखनान् लिखित्वा वितरणं करोति। कविः लेखान् लिखित्वा वितरणं करोति। उत्तमम्। सीता वेदान् पठित्वा पण्डिता भवति। उत्तमम्। रामः श्लोकान् पठित्वा ज्ञानं सम्पादयति। माता पुत्रान् स्मृत्वा रोदिति। सः छात्रान् पृष्ट्वा सूचयति। अहं प्रश्नान् पृष्ट्वा उत्तरं लिखामि। उत्तमम्। महेशः शिक्षकान् नत्वा गच्छति। सतीशः गायकान् दृष्ट्वा वदति। उत्तमम्। भवान् वदतु। जनाः नटान् दृष्ट्वा सन्तुष्टाः। अहं देवान् स्मृत्वा पठामि। सः पाठान् पठित्वा उत्तरं जानाति। सः आसन्दान् क्रीत्वा गच्छति। उत्तमम्। अहं ग्रन्थान् दृष्ट्वा लिखामि। उत्तमम्। अहं श्लोकान् लिखित्वा क्रीडामि। कृषिकः वृषभान् नीत्वा कर्षति। शिक्षकः पाठान् पाठयित्वा गच्छति। अहं ग्रन्थान् पठित्वा विषयं सङ्गृह्णामि। सः कोशान् नीत्वा स्थापयति। उत्तमम्। भवन्तः अकारान्त नपुंसकलिङ्ग शब्दानाम् आकारान्त स्त्रीलिङ्ग शब्दानां रूपाणि द्वितीया विभक्तौ जानन्ति एव। अहम् एकवचनवाक्यं वदामि, भवन्तः तस्य बहुवचने परिवर्त्य वदन्तु। यथा अहं वदामि, सः वार्तां श्रुत्वा वदति। भवन्तः वदन्तु, सः वार्ताः श्रुत्वा वदति। इदानीं वदामः। अहं वदामि, सः वार्तां श्रुत्वा वदति। सेवकः वाटिकां गत्वा कार्यं करोति। सा पत्रिकां पठित्वा स्थापयति। सीता मालां क्रीत्वा आगच्छति। सः कार्यं कृत्वा गच्छति। भवान् वाक्यं दृष्ट्वा वदतु। सा वस्त्रं नीत्वा प्रक्षालयति। भीमः फलं खादित्वा निद्राति। फलं फलानि, फलानि न फलानि। पुनः वदन्तु। सः वस्त्रं क्रीत्वा ददाति। राधा चित्रं लिखित्वा गच्छति। सेवकः द्रोणीं नीत्वा स्थापयति। सा दर्वीं नीत्वा क्षालयति। घटीं दृष्ट्वा समयं जानाति। नदीं दृष्ट्वा आनन्दम् अनुभवति।
गीता सखीं पृष्ट्वा वदति गोविन्दः कूपीं नीत्वा आनयति भवन्तः इकारान्त उकारान्त ऋकारान्त शब्दानां रूपाणि द्वितीया विभक्तौ कथं भवन्ति इति जानन्ति एव। इदानीं तानि रूपाणि उपयुज्य भवन्तः एकैकं वाक्यं वदन्तु। भवान् वदतु। रामः गिरीन् दृष्ट्वा चिन्तयति। उत्तमम्। सेवकः प्रभून् दृष्ट्वा नमति। अहं भ्रातॄन् पृष्ट्वा सूचयामि। उत्तमम्। बन्धून् दृष्ट्वा अहं सन्तुष्टः भवामि। उत्तमम्। सैनिकः अरीन् ताडयित्वा प्रेषयति। भवती वदतु। सेतून् दृष्ट्वा बालकः सन्तुष्टः भवति। जन्तून् पीडयित्वा आनन्दं न अनुभवतु। उत्तमम्। सः साधून् दृष्ट्वा नमस्करोति। पाठ्यबिन्दून् गृहीत्वा शिक्षकः पाठयति। उत्तमम्। भिक्षुकः कृपालून् दृष्ट्वा धनं याचते। क्रीडालून् दृष्ट्वा आनन्दम् अनुभवन्ति। उत्तमम्। पशून् पालयित्वा सः धनं सम्पादयति। सः धनं सम्पादयति। पूर्णवाक्यं वदतु। पशून् पालयित्वा सः धनं सम्पादयति। शत्रून् दृष्ट्वा भीतः भवति। उत्तमम्। अहं गुरून् नत्वा वदामि। गुरून् नत्वा वदामि। वदतु। अहं गुरून् नत्वा वदामि। माता शिशून् गृहीत्वा नगरं गच्छति। उत्तमम्। अब आप द्वितीय विभक्ति के साथ त्वा प्रत्ययांतों का प्रयोग समझ गए होंगे। वयम् इदानीम् एकं सुभाषितं शृणुमः। साहित्य संगीत कला विहीनः साहित्य संगीत कला विहीनः साक्षात् पशुः पुच्छ विषाणहीनः तृणं न खादन्नपि जीवमानः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनां तद्भागधेयं परमं पशूनां साहित्य संगीत कला विहीनः साक्षात् पशुः पुच्छ विषाणहीनः तृणं न खादन्नपि जीवमानः तृणं न खादन्नपि जीवमानः तद्भागधेयं परमं पशूनां तद्भागधेयं परमं पशूनां यत् सुभाषितम् इदानीं श्रुतवन्तः तस्य तात्पर्यम् एवम् अस्ति। गद्यात्मकं पद्यात्मकं च काव्यं विचारप्रधानं च शास्त्रं साहित्यशब्देन विवक्षितम्। साहित्येन ज्ञानम् अभिवर्धते, संगीतेन शिल्पकलया च आत्मसन्तोषः भवति। एषु त्रिषु एकस्य वा ज्ञानं मानवस्य आवश्यकम्। यदि एकस्मिन् विषये वा यस्य उत्साहः नास्ति सः पशुः एव। पशुषु पुच्छं शृङ्गे च भवन्ति। एतस्मिन् तानि न सन्ति इत्येव भेदः। अपरोऽपि भेदः अस्ति। एषः तृणं न खादति, पशवः तु तृणं खादन्ति एव। एतत् पशूनां परमं भाग्यम् एव। अन्यथा पशूनां तृणम् एव दुर्लभं स्यात्।
सुभाषित का अर्थ मनुष्य को साहित्य, संगीत या कला, इन तीनों में से कम किसी एक का परिचय होना चाहिए। जो आदमी इन तीनों से भी विहीन है वह साक्षात पशु है, लेकिन उनके पूंछ और श्रृंग नहीं होते। वह चारा खाने के बिना भी जीता है। चारा खाने के बिना जीना तो पशुओं का भाग्य है, नहीं तो उनका आहार भी दुर्लभ होगा। अहम इदानीम एकां कथां कथयामि, सावधानं शृण्वन्तु। कश्चन साधुः आसीत्। सः वीतरागः, सर्वसंगपरित्यागी च आसीत्। कदाचित् तस्य देशस्य महाराजः साधोः दर्शनार्थं तत्र आगतवान्। तदा साधुः केवलं कौपीनं धृत्वा कस्यचित् वृक्षस्य अधः उपविश्य ध्यानमग्नः आसीत्। महाराजः साधुः समीपं गत्वा साञ्जलिबन्धं प्रणामं कृतवान्। साधुः नेत्रे उन्मील्य दृष्टवान्। स्वसमीपम् आगत्य प्रणामं कृतवन्तं महाराजं दृष्ट्वा सः विस्मितः अभवत्। उक्तवान् च, भोः, अहं तु कश्चन निर्धनः, कथं मादृशस्य निर्धनस्य भवान् एवं सम्माननं करोति इति। महाराजः उक्तवान्, साधो, भवान् तु त्यागी अस्ति। समाजे त्यागिनः पुरुषाः एव सर्वाधिकम् आदरणीयाः इति। तत् श्रुत्वा साधुः झटिति उत्थितवान्। महाराजस्य समीपं गत्वा, भोः महाराज, क्षम्यताम्, भवान् त्यागिनः पुरुषाः वन्दनार्हाः इति उक्तवान्। तर्हि भवान् एव अत्र नमस्कर्तुं योग्यः, यतः भवान् त्यागी अस्ति। अतः भवन्तमेव प्रथमम् अहं नमस्करोमि इति। महाराजः आश्चर्येण, महात्मन्, अहं तु भोगी न त्यागी, कथं भवान् मां नमस्करोति इति पृष्टवान्। तदा साधुः प्रत्युत्तरं दत्तवान्, यः महालाभस्य कृते अल्पस्य लाभस्य त्यागं करोति सः श्रेष्ठः, उत अल्पस्य लाभस्य कृते महालाभस्य त्यागं करोति सः श्रेष्ठः। अनयोः कः श्रेष्ठः, कः त्यागी इति। महात्मन्, यः महालाभस्य कृते अल्पस्य त्यागं करोति सः बुद्धिमान्, न त्यागी। यः महालाभं त्यक्त्वा अपि अल्पेन लाभेन एव सन्तुष्टः भवति सः एव त्यागी इति महाराजः उक्तवान्। साधुः उक्तवान्, महाराजा, तर्हि भवान् एव त्यागी, अहं तु बुद्धिमान्, यतः मया नश्वरस्य दुःखपूर्णस्य सांसारिकभोगस्य त्यागः कृतः। अतः मम त्यागः न महान्। भवता तु सांसारिकभोगस्य कृते आनन्ददायिनः परमात्मनः एव त्यागः कृतः। सांसारिकभोगेन एव भवान् सन्तुष्टः अस्ति, न अहम्। अहं तु अल्पस्य त्यागं कृत्वा महान्तं परमात्मानं प्राप्तुमिच्छामि इति। साधोः वचनेन महाराजस्य ज्ञानोदयः अभवत्। आत्मलाभस्य कृते सांसारिकभोगस्य त्यागः एव श्रेष्ठः इति सः ज्ञातवान्। ततः साधुं प्रणम्य प्रतिनिवृत्तः। कथायाः अर्थः ज्ञातः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।